प्राक्कक्षायां प्राणस्य निरूपणं दृष्टम्। अस्यां कक्षायां तावत् वायोः अप्रत्यक्षत्वम् इति यः विचारः तं पश्यामः। तत्र ग्रन्थकारेण उक्तं स्पर्शानुमेयः वायुः इति, नाम स्पर्शलिङ्गक अनुमानं भवति, तादृश अनुमितौ वायुः विषयः अस्ति। वायुः प्रत्यक्षेण ज्ञातुं न शक्यते। यथा अत्र वृक्षः पृथिव्यामत्र भवति, वृक्षः प्रत्यक्षेण ज्ञातुं शक्यते। चक्षुरिन्द्रियेण वृक्षस्य ज्ञानं भवति, त्वगिन्द्रियेणापि वृक्षस्य ज्ञानं सम्भवति। अनन्तरं जलमपि तथैव, चक्षुरिन्द्रियेणापि ज्ञानं भवति, त्वगिन्द्रियेणापि जलस्य ज्ञानं सम्भवति। अग्नेः अपि तथा चक्षुरिन्द्रियेण त्वगिन्द्रियेण प्रत्यक्षं भवति। परन्तु वायोः तावत् चक्षुरिन्द्रियेण वा अथवा त्वगिन्द्रियेण वा उभयथापि प्रत्यक्षं न जायते, ज्ञानं न जायते इति वदन्ति प्राचीनाः। नैयायिकाः एवं कथयन्ति। तर्हि तत्र किमर्थं तत्र प्रत्यक्षं न जायते इत्यङ्गीक्रियते? एतेषु सर्वेषु प्रत्यक्षत्वम् अङ्गीक्रियते, वायोः प्रत्यक्षत्वं किमर्थं नास्ति इति चेत् तत्र एकं कारणं वर्तते। किं तत् कारणमिति पश्यामः। एते सर्वेपि द्रष्टुं शक्यन्ते, न तथा वायुः इति तस्य सत्तायां प्रत्यक्षं प्रमाणं न भवति। सत्तायां नाम वायुः अस्ति इत्यत्र किं प्रमाणम् इति प्रश्नः भवति। इदानीं वृक्षः अस्ति इत्यत्र किं प्रमाणं? प्रत्यक्षमेव प्रमाणं। वयं चक्षुरिन्द्रियेण तस्य अनुभवः सम्भवति अस्माकम्। एवञ्च अग्नेः सत्त्वे किं प्रमाणं? प्रत्यक्षं प्रमाणं। तद्वत् वायुः अस्ति इत्यत्र किं प्रमाणं? वायुः वर्तते चेदेव अयं विचारः सर्वोऽपि सम्भवति इति वायुः सत्तायाम् इदानीं प्रश्नः आपन्नः, वायुः अस्ति न वा इति। सत्ता नाम अस्मदीय सत्ता जातिरिति न, विद्यमानत्वम् इति। वायोः विद्यमानत्वे प्रत्यक्षं प्रमाणं तावत् न भवति इति। तर्हि किमर्थं वायुः प्रत्यक्षेण न गृह्यते इति प्रश्नः भवति। एतत् सर्वं गृह्यते, वायुः किमर्थं न गृह्यते इति प्रश्नः भवति। तदर्थमुच्यते द्रव्यप्रत्यक्षं प्रति उद्भूतरूपस्य कारणत्वेन वायुः तदभावात् न प्रत्यक्षता इति अनुमानेन वायोः सिद्धिः। एवं कथमस्ति? द्रव्यस्य प्रत्यक्षं यद्यपेक्षते तर्हि तत्र उद्भूतरूपम् अपेक्षते। यस्य द्रव्यस्य प्रत्यक्षम् ईप्सितं तस्मिन् द्रव्ये उद्भूतरूपं वर्तते चेदेव तत् प्रत्यक्षे भवितुमर्हति इत्यभिप्रायः। उदाहरणार्थं पूर्वम् अत्र वृक्षस्य जलस्य वह्नेः प्रत्यक्षं भवति। तत्र सर्वत्रापि उद्भूतरूपं वर्तते। वृक्षे तावत् अत्र उद्भूत हरितवर्णः वर्तते। अनन्तरं जले तावत् अभास्वरशुक्लरूपमस्ति, तेजस्वी भास्वरशुक्लरूपं वर्तते। उद्भूतरूपाणि वर्तन्ते तेषु सर्वेषु अपि द्रव्येषु इति कृत्वा तेषां प्रत्यक्षम् अङ्गीकर्तुं शक्यते। वायुस्थले तावत् वायु उद्भूतरूपं समवायेन नास्ति। अस्माभिः पूर्वमेव दृष्टं, रूपरहितत्वम् इत्येव वायुलक्षणे घटकीभूतमस्ति एकन्दलं। तर्हि तत्र रूपमेव नास्ति, तर्हि उद्भूतरूपं कथं भवेत्? अतः उद्भूतरूपं वायु नास्ति इति कृत्वा तत्र कारणाभावात् प्रत्यक्षं न जायते, द्रव्यप्रत्यक्षं न जायते। अतः वायोः विद्यमानत्वे किं प्रमाणम् इति चेत् प्रत्यक्षं प्रमाणम् इति वयं वक्तुं न प्रभवामः। तस्मात् अनुमानं तत्र प्रमाणं भवति इति स्वीक्रियते। एवम् अतः अनुमानेन वायोः सिद्धिः सम्भवति। तर्हि अनुमानं चेदेकः हेतुरपेक्षते। हेतुः कः इति चेत् तत्र उक्तं, तत्र हेतुः विजातीयः अनुष्णाशीतस्पर्शः। ग्रन्थकारेण तदेव उक्तं, स्पर्शानुमेयः वायुः, स्पर्शेण अनुमेयः अस्ति। स्पर्शेण नाम स्पर्श अनुरोधेन जायमाना या अनुमितिः, तत्र विषयः भवति वायुः इति। तस्मात् स्पर्शः एव तत्र अनुष्णाशीतस्पर्शः एव तत्र लिङ्गं भवति इति ग्रन्थकारेण प्रतिपादितं। तस्मात् अनुमानेन वायोः सिद्धिः द्रष्टव्या। तत्र अनुमानं तर्हि कथम् अनुमानं तत्र कर्तुं शक्यते इति ग्रन्थकारेण स्वयं प्रतिपाद्यते। तथा हि योऽयं वायौ वाति सति अनुष्णाशीतस्पर्शः उपलभ्यते सः क्वचिदाश्रितः गुणत्वात् रूपवत् इति। किं योऽयं वायौ वाति सति, अयं यः वायुः तस्य वाति सति नाम वहनकाले, वायौ वाति सति वहनकाले
यः अयम् अनुष्णाशीतस्पर्शः उपलभ्यते वायोः वहनकाले, नाम एवं चिन्त्यताम् कश्चित् पुरुषः पर्वतस्य उपरि स्थितः, तत्र महान् वायुः वहति, तादृशवायोः वहनकाले कश्चित् अनुष्णाशीतस्पर्शः भासते। अत्र इदानीं द्रष्टुं प्रभवामः, इयं बालिका अत्र स्थिता वर्तते, पर्वतस्य उपरि अथवा शिलायाः उपरि स्थिता अस्ति, तत्र एवं तत्र वायुः वहति, तस्याः केशाः अपि तत्र एतत् कुर्वन्ति इति वयं द्रष्टुं प्रभवामः। तस्मात् अत्र वायोः वहनमस्ति। अस्याम् अवस्थायां तावत् अनुष्णाशीतस्पर्शः अनुभूयते। अतः वायौ वाति सति तस्मिन् काले यः अयम् अनुष्णाशीतस्पर्शः उपलभ्यते नाम अनुभूयते, सः अनुष्णाशीतस्पर्शः सः क्वचिदाश्रितः। एतावत्पर्यन्तम् अनुमानं तावत् अत्र पक्षनिर्देशः, पक्षस्य सिद्धिर्भवति इत्येतावत् निरूपितं। सः इत्यनेन पक्षनिर्देशः क्रियते। सः तादृशः वायुवहनकाले अनुभूयमानः यः अनुष्णाशीतस्पर्शः क्वचिदाश्रितः गुणत्वात् इति। क्वचिदाश्रितः इत्यस्य कः अभिप्रायः? कस्मिंश्चित् अधिकरणे अयं वर्तते। अयं यः अनुभूयमानः अनुष्णाशीतस्पर्शः अयं कस्मिंश्चित् अधिकरणे वर्तते। किमर्थम्? गुणत्वादेव। यो यः गुणः सः सर्वोऽपि कस्मिंश्चित् द्रव्ये भवति। एवम् अतः यत्र यत्र गुणत्वं तत्र सर्वत्र कस्मिंश्चित् विद्यमानत्वं वर्तते। एतदेव क्वचिदाश्रितत्वम् इति। तस्मात् अत्रापि अनुष्णाशीतस्पर्शः स्पर्शेऽन्तर् भवति नाम अयं गुणः, तत्र गुणत्वमस्ति, तर्हि अत्र क्वचिदाश्रितत्वम् अवश्यम् अपेक्षते। अत्र दृष्टान्तः अस्ति रूपं। रूपमपि गुणः अस्ति। रूपस्य पृथिव्यादिषु आश्रितत्वम् अस्ति, पृथिव्याद्याश्रितत्वं रूपस्य वर्तते। तदनुरोधेन अस्य अनुष्णाशीतस्पर्शस्य अपेक्षते इति अभिप्रायः। एवम् अत्र अनुमानं लब्धं, सः तादृशवायुवहनकाले अनुभूयमानः अनुष्णाशीतस्पर्शः क्वचिदाश्रितः गुणत्वात् रूपवत् इत्यनुमानं तावत् ग्रन्थकारेण प्रतिपादितम्। एवम् एतदेव अत्र उक्तं, यो यः गुणः सः सर्वोऽपि कस्मिंश्चित् द्रव्ये समवायेन भवति चिन्तितमेव। तथा च वायोः वहनकाले अनुभूयमानः अपि विजातीयः अनुष्णाशीतस्पर्शः कस्मिंश्चित् द्रव्ये समवायेन वर्तते इति सिद्धम्। अत्र विजातीयः इति किमर्थम् उच्यते इति चेत् अनुष्णाशीतस्पर्शः पृथिव्यामप्यस्ति, तादृश अनुष्णाशीतस्पर्शः अत्र नास्ति, परन्तु ईषद् विजातीयः अनुष्णाशीतस्पर्शः वर्तते इति द्योतनार्थं पृथिव्यपेक्षा वैलक्षण्यप्रतिपादनार्थमेव अत्र विजातीयत्वम् इति सामान्यतः प्रतिपाद्यते। तर्हि अत्र ग्रन्थकारेण यथा प्रतिपादितं तदनुरोधेन अत्र एवं स्थलं भवति, अनुमानप्रक्रिया भवति। वायुसमवेत क्रियासमानकालिक प्रत्यक्षविषयः यः विजातीयः अनुष्णाशीतस्पर्शः, एतावत्पर्यन्तं पक्षस्य विवरणमस्ति। एवं ग्रन्थकारेण किमुक्तं? वायौ वाति सति नाम कः अभिप्रायः? वायौ काचित् क्रिया अस्ति, तदेव वायुसमवेता क्रिया। वाति सति नाम वायोः काचित् क्रिया वर्तते इति अवगम्यते। तत्र एव नैयायिकरीत्या उच्यते वायुसमवेता क्रिया। अनन्तरं वाति सति नाम तस्मिन् काले, वायोः क्रियायाः काले, वायुगतक्रियायाः समानकाले इत्यभिप्रायः। तदेव अत्र उक्तं वायुसमवेतक्रिया समानकालिका। समानकाले किं जायते इति चेत् तत्र ग्रन्थकारेण उक्तं वाति सति अनुष्णाशीतस्पर्शः उपलभ्यते, नाम वाति सति किञ्चित् उपलभ्यते। तर्हि समानकालः कयोः इति चेत् क्रिया एवञ्च प्रत्यक्षम्, अनयोः समानकालिकत्वम् अस्ति। वायु यदा क्रिया भवति तत्काले किञ्चित् प्रत्यक्षं जायते इत्यभिप्रायः। अतः वायुसमवेतक्रियायाः समानकालिकं यत् प्रत्यक्षं, तस्मिन् प्रत्यक्षे विषयीभूतः यः विजातीयः अनुष्णाशीतस्पर्शः, पक्षस्य निर्देशः, पक्षस्य विवरणमिति वक्तुं प्रभवामः। सः इति पक्षनिर्देशः, सः क्वचिदाश्रितः गुणत्वात् रूपवत्। इदं सर्वम् अस्माभिः ग्रन्थकार उक्त पङ्क्तौ एव अयमर्थः दृष्टः अस्ति। एवम् अत्र पक्षः कः इति चेत् वायुसमवेताया क्रिया तत् समानकालिकं यत् प्रत्यक्षं तस्य विषयः यः अनुष्णाशीतस्पर्शः, विजातीयः अनुष्णाशीतस्पर्शः, सः अत्र पक्षः इति अस्माभिः पूर्वमेव दृष्टम्। अनन्तरं साध्यं किम् इति चेत् क्वचिदाश्रितत्वं साध्यमित्युक्तम्। अस्यैव विवरणं किम् इति चेत् क्वचित् समवेतत्वं। क्वचिदाश्रितत्वम् इत्यस्यैव प्रकृतस्थले कः अर्थः स्वीक्रियते इति चेत् क्वचित् समवेतत्वम् इत्यर्थः स्वीक्रियते।
भेदः कः इति चेत् नाम तथा महान् भेदो नास्ति। क्वचिदाश्रितत्वं नाम किञ्चित् द्रव्यनिष्ठ अधिकरणता निरूपित आधेयता क्वचिदाश्रितत्वम् इत्यर्थः। क्वचित् विद्यमानत्वम् इति नाम तत्र सम्बन्धः अनपेक्षितः। एवं सम्बन्धादिकमनादाय किञ्चित् द्रव्यं निरूपिता आधेयता एव क्वचिदाश्रितत्वं। परन्तु अत्र विवक्षा कीदृशी अस्ति, तथा येन केनचित् सम्बन्धेन विद्यमानत्वमिति न, परन्तु समवायसम्बन्धेन विद्यमानत्वमित्यभिप्रायः अस्ति। अतः क्वचिदाश्रितत्वमिति त्यक्त्वा क्वचित् समवेतत्वमिति साध्य कुक्षौ निवेशयामः। एवं वैलक्षण्यं जातं। क्वचिदाश्रितत्वं नाम किञ्चित् द्रव्य निरूपिता आधेयता, येन केनचिदपि सम्बन्धेन अवच्छिन्न आधेयता भवतु, सा क्वचिदाश्रितत्वमिति पदेन उच्यते। क्वचित् समवेतत्वं नाम किञ्चित् द्रव्य निरूपिता समवायसम्बन्धावच्छिन्ना आधेयता। एवं आधेयतायां संकोचः जातः। एवं तर्हि समवायतत्वमिति किमर्थं स्वीकृतमिति चेत् तात्पर्यानुरोधेन क्वचित् समवेतत्वमिति साध्यत्वेन स्वीक्रियते अस्माभिः। अस्यैव परिष्कारः कः इति चेत् किञ्चिन् निरूपित समवायसम्बन्धावच्छिन्ना आधेयता। तर्हि साध्यं किं? किञ्चिन् निरूपित समवायसम्बन्धावच्छिन्ना आधेयत एव अत्र साध्यम् इति स्वीक्रियते। तदेव अत्र किञ्चित् द्रव्यनिरूपिता अथवा किञ्चित् द्रव्यनिष्ठ अधिकरणता निरूपिता या समवायसम्बन्धावच्छिन्ना आधेयता इयमेव क्वचित् समवेतत्वमित्युच्यते। एवं तत्र समवेतत्वं नाम किम् इति चेत् समवायसम्बन्धावच्छिन्न आधेयता नाम समवेतत्वं। क्वचित् इति योजिते चेत् किञ्चित् द्रव्यनिरूपिता समवायसम्बन्धावच्छिन्न आधेयता एव क्वचित् समवेतत्वं भवति इति ज्ञातुं प्रभवामः। एवञ्च पक्षस्यापि विवरणं दृष्टं, साध्यस्यापि विवरणं दृष्टम्। तर्हि इदानीम् अनुमानं सम्भवति इत्येतदनुरोधेन गुणत्वानुरोधेन क्वचित् समवेतत्वं नाम कस्मिंश्चित् द्रव्ये समवायेन अयमनुष्णाशीतस्पर्शः अस्ति इति साधयितुं शक्यते इत्यभिप्रायः कथितः। तदुत्तरकाले अस्मिन् अनुमाने कश्चित् दोषः अस्ति इति तदनुरोधेन अनुमानान्तरम् अग्रे निरूप्यते। कः सः दोषः इति प्रथमतः पश्यामः। अत्र पक्षाप्रसिद्धिरूपदोषः भवति। कथम् इति चेत् वायुः यदि एतावता प्रमाणान्तरेण न सिद्धः तर्हि तद् घटितः पक्षः अपि न सिद्ध्यति इति। अयं सर्वोऽपि प्रयासः किमर्थम् इति चेत् वायोः प्रत्यक्षप्रमाणेन ज्ञानं न सम्भवति। एतेषां प्रत्यक्षप्रमाणेन ज्ञानं सम्भवति, वायोः तावत् सत्तायां प्रत्यक्षं प्रमाणं न भवति इति विचारः आरब्धः। अतः अनुमानम् उक्तम्। तर्हि अनुमानप्रवृत्तिकाले नाम अनुमानं यावत् विषयं प्रापयति तस्मिन् काले वायुः प्रमाणान्तरेण नैव सिद्धः इत्यङ्गीकार्यम्। अनुमानेन वायुः सिद्ध्यति चेत् अनुमान उत्तरकाले वायुः सिद्धिः भवति। तर्हि अनुमानात् पूर्वं वायुः न सिद्धः इति स्थितिः। तर्हि वायुः एव यदि एतावता प्रमाणान्तरेण न सिद्धः, एतावता नाम अनुमानात् पूर्वं न सिद्धः चेत् तद् घटितः पक्षः कथं सिद्ध्यति? पक्षनिर्देशः कथं कृतः? वायुसमवेतक्रियासमानकालिक इत्युक्तं। तर्हि वायुः एव न सिद्धः, तर्हि तादृशवायुघटितपक्षः कथं सिद्ध्यति? अप्रसिद्धिर्भवेत्। एवं यथा शशशृङ्गस्य भागः इति वदामः। एवं शशशृङ्गमेव अप्रसिद्धं, तर्हि शशशृङ्गस्य भागः प्रसिद्ध्यति वा? न प्रसिद्ध्यति। तद्वत् अत्र स्थितिरस्ति। अतः अत्र पक्षाप्रसिद्धिरूपदोषः भवति इति तत् एवं परम्परायाम् एवं तावत् तत्र निरूप्यते। तद् विशदतया पश्यामः। किमिति चेत् वायुसमवेत क्रियासमानकालिक प्रत्यक्ष विषय विजातीय अनुष्णाशीतस्पर्शः अस्माकं पक्षः अस्ति। एवं पक्षे पक्षता वर्तते। तर्हि पक्षता को वर्तते इति चेत् एतादृश विजातीय अनुष्णाशीतस्पर्शे पक्षता अस्ति। पक्षतायाः अवच्छेदकं किम् इति चेत् विजातीय अनुष्णाशीतस्पर्शत्वम्। एवं विजातीय अनुष्णाशीतस्पर्शत्वं पक्षतायाः अवच्छेदकमस्ति। एवञ्च वायुसमवेत क्रियासमानकालिक प्रत्यक्ष विषयत्वम् एतदपि पक्षतायाः अवच्छेदकमस्ति। पक्षतायाः अवच्छेदकद्वयं विजातीय अनुष्णाशीतस्पर्शत्वं वायुसमवेत क्रियासमानकालिक प्रत्यक्ष विषयत्वम् इति। सम्यक्। तर्हि पक्षतायाः अवच्छेदकं नाम किं? पक्षतानिष्ठ अवच्छेद्यता निरूपित अवच्छेदकताश्रयः वायुसमवेत क्रियासमानकालिक प्रत्यक्ष विषयत्वं भवति इति अस्माभिर्दृष्टं। तस्मात् एतद् यद् विषयत्वं तत् पक्षतायाः अवच्छेदकम्।
एवं तर्हि इदानीं विषयत्वे अवच्छेदकता अस्ति। अस्याः अवच्छेदकतायाः अवच्छेदकः कः इति चेत् वायुसमवेत क्रियासमानकालिकप्रत्यक्षम्। एवं वायुसमवेत प्रत्यक्षविषयत्वं पक्षतायाः अवच्छेदकं, पक्षतायाः अवच्छेदकतायाः अवच्छेदकं किम् इति चेत् वायुसमवेत क्रियासमानकालिकप्रत्यक्षम्। सम्यक्। इदानीम् इदमपि समानकालिकप्रत्यक्षम् इति यद् वर्तते तत् पक्षतावच्छेदकतायाः अवच्छेदकमस्ति। अस्मिन्नपि अवच्छेदकता अस्ति। किं निरूपिता अवच्छेदकता इति चेत् पक्षतावच्छेदकतानिष्ठ अवच्छेद्यता निरूपित अवच्छेदकता। सम्यक्। तादृश अवच्छेदकताश्रयः अस्ति वायुसमवेत क्रियासमानकालिकप्रत्यक्षम्। अस्य एतन्निष्ठ अवच्छेदकतायाः अवच्छेदकः कः इति चेत् वायुसमवेत क्रियासमानकालः, समानकालिकत्वं वा। एवं वायुसमवेत क्रियासमानकालिकत्वम्। एतत् किमस्ति? पक्षतायाः या अवच्छेदकता, पक्षता निरूपिताया अवच्छेदकता, तन्निरूपिताया अवच्छेदकता, तन्निरूपिताया अवच्छेदकता, तदा तस्य आश्रयः अस्ति वायुसमवेत क्रियासमानकालः। तस्मात् अयं पक्षतावच्छेदकतावच्छेदकतायाः अवच्छेदकः भवति समानकालः। तर्हि तत्रापि अवच्छेदकता अस्ति। एवं तादृश अवच्छेदकतायाः अवच्छेदकम् अन्यत् किञ्चित् वर्तते। किं तत् इति चेत् अवच्छेदकतानिष्ठ अवच्छेद्यता निरूपित अवच्छेदकताश्रय भवति वायुसमवेता क्रिया। एवं वायुसमवेता क्रिया अपि अवच्छेदिका अस्ति। तर्हि तत्रापि अवच्छेदकता, तर्हि क्रियानिष्ठ अवच्छेदकता इति जातम्। तस्याः अवच्छेदकतायाः पुनः अवच्छेदकः कः इति चेत् वायुसमवेतत्वम्। वायुसमवेतत्वम् इत्यपि अवच्छेदकतायाः अवच्छेदकम्। तर्हि तत्र अवच्छेदकता अस्ति। वायुसमवेतत्वे अवच्छेदकता अस्ति। वायुसमवेतत्वनिष्ठ अवच्छेदकतायाः अवच्छेदकः कः इति चेत् वायुः। सम्यक्। तस्मात् वायुः कीदृशः जातः इति चेत् एवं गच्छामः। इदानीं वायुः पक्षतावच्छेदकतावच्छेदकतावच्छेदकतावच्छेदकतावच्छेदकतायाः अवच्छेदकः अस्ति। सम्यक्। पक्षता तन्निरूपिताया अवच्छेदकता विषयत्वे विद्यमाना, तादृश अवच्छेदकता निरूपिताया अन्यावच्छेदकता प्रत्यक्षे विद्यमाना, तादृश अवच्छेदकता निरूपिता अवच्छेदकता समानकाले विद्यमाना, तादृश समानकाले विद्यमान अवच्छेदकता निरूपिता अवच्छेदकता क्रियायां विद्यमाना, तादृश क्रियागत अवच्छेदकता निरूपित अवच्छेदकता वायुसमवेतत्वे विद्यमाना, वायुसमवेतत्वे विद्यमान अवच्छेदकतायाः या अवच्छेदकः अस्ति वायुः। तस्मात् वायुः पक्षतावच्छेदकतावच्छेदकतावच्छेदकतावच्छेदकतावच्छेदकतावच्छेदकतायाः अवच्छेदकः भवति इति आशयः। सम्यक्। एतावता किं प्रतिपादितमस्ति अस्माभिः इति चेत् वायुः पक्षतावच्छेदककुक्षौ प्रविष्टः अस्ति परम्परया। तर्हि वायुः यदि अप्रसिद्धः, अनुमितेः पूर्वं वायुः न प्रसिद्धः, न प्रसिद्ध इत्यस्य कः अभिप्रायः? सः प्रमाणान्तरेण न सिद्धः। तर्हि एतद् अप्रसिद्धः यदि पक्षकुक्षौ प्रविष्टः तर्हि सम्पूर्णपक्षः अप्रसिद्धो भवति। एवं सम्पूर्णपक्षः अप्रसिद्धः नाम पक्षाप्रसिद्धिरूपदोषः भवति। अस्यैव दोषस्य किमुच्यते इति चेत् पक्षतावच्छेदक अभाववत् पक्षः इति। पक्षतावच्छेदक नाम पक्षता अत्र द्रष्टुं प्रभामः। कश्चित् पक्षः भवति अनुमाने, तस्मिन् पक्षे पक्षता, पक्षतायाः यद् अवच्छेदकं तादृश अवच्छेदकं पक्षे यदि न प्रसिद्ध्यति, पक्षतायाः अवच्छेदकं यदि पक्षे न प्रसिद्ध्यति तर्हि पक्षाप्रसिद्धिरूपदोषः। एतदेव पक्षतावच्छेदक अभाववत् पक्षः इति दोषः। दर्शितरीत्या किं भवति इति अस्माभिर्दृष्टमेव। एकवारं पठामः। वायुः पक्षतावच्छेदकतावच्छेदकतावच्छेदकतावच्छेदकतावच्छेदकतायाः अवच्छेदकः अस्ति परम्परया। एवं दृष्टं। तर्हि सः यदि अप्रसिद्धः, तस्य नाम वायोः यद्यप्रसिद्धत्वं, तर्हि परम्परया पक्षतावच्छेदकमप्यप्रसिद्धं भवति। किमर्थम् इति चेत् वायुः अवच्छेदकः अन्ततो गत्वा, तर्हि तदवच्छिन्न अवच्छेदकता तदवच्छिन्न
यः यद्वायुसमवेतत्वं नाम तद्विशिष्टं यद्वायुसमवेतत्वं तद्विशिष्टाया क्रिया तादृशक्रिया विशिष्टाया समानकालिकता तादृशसमानकालकत्वविशिष्ट यत् प्रत्यक्षं तादृशप्रत्यक्षविशिष्टं यत् प्रत्यक्षविषयत्वं तद्विशिष्टः पक्षः न भवति। एतत् प्रत्यक्षविषयत्वमेव अप्रसिद्धम्, अतः पक्षतावच्छेदकम् अप्रसिद्धम्। किमर्थम्? अत्र वायुः घटकत्वेन अस्ति। पक्षतावच्छेदकम् अप्रसिद्धं चेत् पक्षतावच्छेदक अभाववत् पक्षः इति दोषः सम्भवति इति अभिप्रायः। अतः परम्परया पक्षतावच्छेदकं वायुसमवेत क्रियासमानकालिक प्रत्यक्षविषयत्वमिति भवति, तदपि अप्रसिद्धमस्ति परम्परया इति कृत्वा पक्षतावच्छेदक अभाववत् पक्षरूपः पक्षाप्रसिद्धिरूपदोषः भवेत्। एवं अतः कथम् अत्र एतादृश दोषः वर्तते इति कृत्वा कथं युष्माभिः तत्र एतादृश अनुमानेन साध्यं साधयितुं शक्यते, साध्यं किमिति क्वचिदाश्रितत्वं साधयितुं शक्यते इति आशङ्का। तद् वारणं कथम् इति अग्रिमकक्षायां पश्यामः। वारणं बहु सुलभं वर्तते, तद् अग्रिमकक्षायां पश्यामः।